శ్రీమద్ వాల్మీకి రామాయణం సుందరకాండం చతుంశ సర్గ రావణేన హనుమన్ నిగ్రహణార్థం ప్రేషిత్య జంబుమాలినో హనుమత వధ सन्दिष्टो राक्षसेन्द्रेण प्रहस्तस्य सुतो बली जम्बुमाली महादंष्ट्रो निर्जकामधनुर्धरः रक्तमाल्याम्बरधरः स्रग्ीरुचिरकुण्डलः महान् विवृतनयनश् छण्डसमरदुर्जयः धनुश्चक्रधनुष्प्रनुश्चक्रधनुःप्रख्यम् रुचिरसायकं विस्फारयानो वेगेन वज्रश वज्रशनि समस्वनम् वज्राशनि समस्वनम् विस्फारयाणो वेगेन वज्राशनि समन् समस्वनं तस्य विस्फारघोषेण धनुषो महता दिशः प्रदिश् प्रदिशश्च न सहसा समपूर्यत रथेन करयुक्तेन तमागतमुदीक्ष्य च स हनुमान् वेगसम्पन्नो जगर्ष च न च तम तारेन विट्टंगस विट्टंगस्थम हनुमंतम महाकपिम जम्बुमाली महातेज विव्याध निशिदैशरेहि अर्धचन्द्रेण वदने शिरस्य केण कर्णिना ब्राह्मी वि, विव्याध नाराचै दशबिस्तु कपिश्वरम तस्य शुश्रुभे ताम्रं शरेणा बिहतम सुक आ, शरेणाभिहतं मुखं शारदीवाम्बुजं फुल्लम् विद्धं भास्करश्मि रश्मिना तत्तस्य रक्तं रक्तेन रज्जितं शुशुभे मुखं यथाकाशे महापद्मं सिक्तं काञ्चनबिन्दुभिः चुकोषे चुकोपबानहतो राक्षसस्य महाकपिः ततः पार्श्वेति विपुलां ददर्शमशिलां तरसांसमुत्पाट्य शिक्षेपजव वद्बलिजवद्बलि तांश रै दशभिः क्रुद्धस् ताडयामास राक्षसः विपन्नं कर्म तत् दृष्ट्वा हनुमान् चण्डविक्रमः सालं विपुलमुत्पाट्य ब्राममासाय वीर्यवान् भ्रामयन्तं कपिं दृष्ट्वा सालवृक्षं महाबलं चिक्षे पशु बहून् वानान् जम्बुमाली सालं चतुर्भिश्चिच्छेद वानरं पञ्च बिभुज उरस्यैकेन बाणेन दशभिस्तु स स्तनान्तरे सशरैः परितु परित ಕ್ರೋಧೇ ನ ಮತಾವೃ ಸರೈ ಪೂರಿತನು क्रोधे नमाहता व्रता तमे वपरिगम ग्रिष्या ब्राह्मायामा स्वेगिता अतिवेगो तिवेगे न ब्राह्मणित्वा महोत्सत महोत्कटा परिगम पातयामा महोरसी तस्य चाय वशिरो नास्ति न बाहु जानु नीना न दनु नरथो नाशास तत्राद्रिष्यंते तेने शवः

किङ्करांश महाबलान् श्रुत्वा क्रोधसंरक्तलोचनः सरोष सरोषसंवर्तिताम्रलोचनः प्रहस्तपुत्रे नियते महाबले अमात्यपुत्रान् अतिवीर्यविक्रमान् निशाचरेण निशाचरेश्वरः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदि काव्ये सुंदरकांडे चतुश्चत्वारिंशः सर्गः